उत्तिष्ठोत्तिष्ठ गोविन्द कृपा निधे उत्तिष्ठ जगतां नाथ यज निद्रां सुखं गुरु पार्श्वद्वये चक्रशङ्ख तीर्थाभ्यामुपलक्षिते शालग्रामाभिदे क्षेत्रे भाजमानायते नमः महागणपते तुभ्यम् नरसिंहस्वरूपिणे नमो भक्तार्तिशमन त्रैलोक्यम् मङ्गलम् कुरु रात्रिर्गता सवितृसूतकराभिमृष्टा पूर्वाङ्गनारुणकरैरभिरञ्जिताद्य प्रासादनीडविहगा सहसा प्रबुद्धा कूटस्थकूटजगतत् पुरुसुप्रभातम् कूजन्ति कोकिलगणा मधुरम् प्रभाते गायन्ति मञ्जुमधुपा कुसुमेषु दृप्ताः अम्भोरुहाणि विकसन्ति हि सूर्यसङ्गात् श्रीनारसिंहजगत् कुरु सुप्रभातम् प्राच्यामुदेति सविता किरणैः प्रकामम् प्रोल्लासयन् विकच पद्मकुलानि नित्यम् प्रोत्साहयन् धरणि देवकुलम् नितान्तम् योगीन्द्रसिंहजगतः गुरु सुप्रभातम् जातमखिलम् गगने विलीनम् भेरीमृदङ्गनिनदा मधुरम् प्रवृत्ताः स्तोतुम् तवामितगुणान् सुजनः समेताः लक्ष्मीरृसिंहजगतः गुरु सुप्रभातुम् पार्श्वस्थतीर्थजलशीकर वाहि वातग सेवापरः कुसुमगन्धविमिश्रितोऽसौ वातिप्रियम् सुजन दुःखनिवारणार्थम् कूटस्थ कूट जगतः कुरु सुप्रभातम् योगीन्द्र सिंह करुणाकर विश्वमूर्ते गोविन्द केशव विभो विबुधाधिपेन्द्र लक्ष्मीश विघ्नहर माधव वासुदेव श्रीनारसिंहजगतः पुरुसुप्रभातम् प्रह्लादुःख विजिहिर्षुरनाथ नाथ स्तम्भम् विभिद्य निरगा विनिगत्य शत्रुम् प्रादर्शयः परहिताचरणैकनिष्ठाम् योगिन्दृसिंह जगत गुरु सुप्रभा देवस्य यस्य मुखपद्ममभूर्गजेन्द्र सिंहेन्द्रयोः सदृशमुत्कच पद्मकान्ति कण्ठादधो कुरु सुप्रभा कूटस्थभूमि विबुधान् तपसि प्रवृत्तान् सन्दृश्य कूटमहिमानमचिन्त्य वीर्यम् स्थितो भूत् कुरु सुप्रभातम् म्पनात् सपदि विप्रगणाश्च भीता संसृत्य वाचम शरीर विनिर्गतान्ते देवर्षि नारदमुनिम् शरणम् प्रयाताः श्रीनारसिंह जगतः कुरु सुप्रभातम् संस्थाप्य देवममरार्चितपादपद्मम् बोधितृमस्थनृगरिम् बहुधाभिपूज्य आचन्द्रतारवसतिम् समुनिर्ययाचे यो जगतः कुरु सुप्रभातम् चन्द्र गरिः परिरक्षणार्थम् दृष्टाम्बरे द्विजवरैः शुभपुष्पवृष्टिः पुष्पवृष्टिः देवैः कृता गगनदुन्दुभि लक्ष्मीन्द्रसिंह कुरु सुप्रभातम् ष्णोपले प्रकटतामभज व्ययित्वम् भक्तेश्च मोक्षवरदम् प्रथित प्रभावम् लोका वदन्ति खलु तम् नरसिंहरूपम् जगत कुरु सुप्रभातम् ेव गाघन कृतामरिरोगनाशम् शङ्ख्येव गाहन पापनाशम् त्वत्पूजनेऽखिलफलम् भगवन् व्यतार्षेः श्रीनारसिंह जगतः कुरु सुप्रभातम् ेश वन्द्यनृहरो श्रुति येयकीर्तौ बाहुद्वये प्रविलसत्वरचक्रशङ्खे अन्तर्गतो वसति कुञ्जरवक्रदेवः योगीन्द्रसिंहजगतः कुरु सुप्रभातम् धिगत्य गजः सिंहव यत्रास्ति तत्र विबुधाधिपगच्छ शीघ्रम् स्वप्ने न्यवेदि गणपेन स भक्त इत्थम् लक्ष्मीन्द्र सिंहजगतः पुरुषु प्रभातम् श्रीमुखो गजमुखम् खलु पश्चिमस्थम् सिंहो विलोकयति गूढतयात्र देवः एवं हि मन्त्रिमुखतः श्रुतवान् स भट्टः कूटस्थ कूटजगतः कुरु सुप्रभातम् आश्चर्यमेतदभिवीक्षितु काम एषः राज्ञा सहैव निरगत्प्रथितः प्रभावः क्षेत्रं च कूटवति सुन्दरमाप सद्यः कुरु सुप्रभातम् ज्ञो गुरुर्नर हरेरवलोकनार्थम् स्वप्नस्य तत्त्वमवगन्तुमनन्यचित्तः दध्युषपूर्णकलशार्घ्य समेत पाणिः कुरु सुप्रभातम्